ॐ श्री गणेशाय नमः। अथ श्री हनुमान कवचम्। गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमम् पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकम्। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमम्। त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभम्। विख्यातानि सहस्राणि नामानि विविधानि च। कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता। को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम्। सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः। श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रयी। मदनुग्रह एवैषा यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ। तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओम्। अस्य श्री हनुमद्दिव्यकवचस्तोत्र मन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः हनुमान देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानेति मन्त्रः। मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहम्। देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचा। सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालंकृतं। प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः। यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः। पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्ष संहरः। हनुमान मे हनु पातु नासिकाङ्घ्रमनासिजित्। चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः। नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ। वक्ष्यः पात्वश्मवक्षःघ्नो महोदरहरोदरम्। केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदमा नाभश्च निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं
नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयम् जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शन संहितायां हनुमान् कवचं श्री हनुमद्देवार्पणमस्तु गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्र मन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचाम् सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतां प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान्
एषान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः। ओम श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिन्यक्ष संहरः। हनुमान मे हनो पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ। वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरम् केसरी नन्दनो मध्यम् पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदमा नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्यूरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयम्। जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्री सुदर्शन संहितायां हनुमान कवचं श्री हनुमद्देवार्पणमस्तु। गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकम्। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमम् त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभम्। विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्वनः। कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः। शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप् छन्दः
श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचाम् सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतां प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् येषान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिन्यक्षसंहरः हनुमान् मे हनो पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षःग्नो महोदरहरोदरम् केसरीनन्दनो मध्यम् पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमा नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावद्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयाम् जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शन संहितायां हनुमान् कवचं श्री हनुमद्देवार्पणमस्तु गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च
कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता। को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम्। सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः। श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः। शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओम्। अस्य श्री हनुमद्दिव्यकवच स्तोत्र मन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः। मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहम्। देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचाम्। सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियम्। संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं। प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः। यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः। पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णौ पात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित्। चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः। नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ। वक्ष्यः पात्वश्मवक्षःघ्नो महोदरहरोदरम्। केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदम नाभश्च निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः। ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयम्। जले ग्रहहरः पातु वने लङ्कावनान्तकृत। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः।
संग्रामे बलवान् पातु अग्नौ लङ्का विदाहकः गृहे मां पातु सर्वत्र कदलीवन मन्दिरः हनुमत कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्री सुदर्शन संहितायां हनुमान कवचं श्री हनुमद्देवार्पणमस्तु गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवच स्तोत्र मन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचाम् सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षः ग्नो
महोदरहरोदरम् केसरीनन्दनो मध्यम् पातु पूर्वम् प्रयत्नतः नाभिम् पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठम् पातु रणे पृष्ठम् नादेयः सर्वदा हितः गुदम् रक्तगुदः पातु गुह्यम् गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलम् जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानाम् शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्याम् सन्ध्यानकारण्याम् रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयम् जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे माम् पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचम् यस्तु पठेद्विद्वान् विचक्षणः तत्फलम् पुरतः सर्वम् वक्ष्यामीह मुनीश्वर श्रीसुदर्शन संहितायाम् हनुमान् कवचम् श्रीहनुमद्देवार्पणमस्तु गन्धमादन शैलस्य पुण्यस्योपरि संस्थितम् सुखासीनम् ब्रह्मपुत्रम् वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठम् तम् नमस्कृत्य यथाक्रमम् पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकम् हे ब्रह्मण्याचितोऽस्माकम् तमेवार्थम् शुभप्रदम् अस्मिन् पूर्वम् हनुमते विक्रमम् जगदुत्तमम् त्वामृतेकः समर्थोऽत्र हनुमत्कवचम् शुभम् विख्यातानि सहस्राणि नामानि विविधानि च कवचम् रामचन्द्रो वै अजपत् परमादरात् एवम् ब्रह्मात्मजम् ब्रह्म नेतावत् कथयस्व नः कानि नामानि किम् छन्दः को ऋषिः किम् च देवता को मन्त्रः केन दिग्बन्धः को विधिः किम् फलम् शुभम् सर्वम् कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यम् तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष याम् ब्रूहि परमर्षयः एतत् प्रश्नम् महापुण्यम् रहस्यम् परमाद्भुतम् कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वम् हि यथा पूर्वम् सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्र मन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतम् बीजम् श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकम् वज्रकायेति कवचम् बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभम् देवारिदर्पापहम् देवेन्द्र प्रमुखम् समस्तयशसम् देदीप्यमानम् रुचाम् सुग्रीवादि समस्तवानरयुतम् सुव्यक्ततत्त्वप्रियम् संरक्तारुणलोचनम् पवनजम् पीताम्बरालङ्कृताम् प्राच्याम् वज्रतनुः पातु आग्नेय्यामग्निनाजितः याम् याम् पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्याम् पातु दैत्यघ्नो
वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्ष संहरः। हनुमान् मे हनो पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ। वक्षः पात्वश्मवक्षः घ्नो महोदरहरोदरम् केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयम्। जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्रीसुदर्शन संहितायां हनुमान् कवचं श्रीहनुमद्देवार्पणमस्तु। गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकम्। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमम् त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभम्। विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः।
शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचाम् सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः। ओम श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पात्विप्रकरणस्यास् तथा शिण्यक्ष संहरः। हनुमान मे हनो पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्र हरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ। वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरम् केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदमा नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्यूरो भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय तत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयम्। जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। श्री सुदर्शन संहितायां हनुमान कवचं श्री हनुमद्देवार्पणमस्तु। गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवोघा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकम्। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्
अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैषा यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्र मन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचाम् सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनो पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षःघ्नो महोदरहरोदरम् केसरीनन्दनो मध्यम् पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठम् नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामाह्यानीय दत्तवान्
संग्रामे तु महामोहान् सर्वदा सर्वतो जयम् जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवन मन्दिरः हनुमत कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्री सुदर्शन संहितायां हनुमान कवचं श्री हनुमद्देवार्पणमस्तु गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोखा महर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवच स्तोत्र मन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवताम् आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचाम् सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु
स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्ष्यः पात्वश्मवक्षः घ्नो महोदरहरोदरम् केसरी नन्दनो मध्यम् पातु पूर्वम् प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठम् नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ओरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामाह्यानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयम् जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शन संहितायां हनुमान् कवचं श्रीहनुमद्देवार्पणमस्तु गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोऽघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकम् हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमम् त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभम् विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्ता एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं
पीताम्बरालङ्कृताम् प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिन्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षःग्नो महोदरहरोदरम् केसरीनन्दनो मध्यम् पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठम् नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जयम् जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसुदर्शन संहितायां हनुमान् कवचं श्रीहनुमद्देवार्पणमस्तु गन्धमादन शैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवोघामहर्षयः आभ्यगम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास् त्रिकालज्ञा जगत्त्रये
मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओम् अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानीति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानम् ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहम् देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणः शोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास् तथा शिण्यक्ष संहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित चतुर्वक्त्रहरो वक्त्रम् पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलीः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्ष्यः पात्वश्मवक्षःग्नो महोदरहरोदरम् केसरीनन्दनो मध्यम् पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदम नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरो भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अनिहि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्ध्यानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयम् जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्री सुदर्शन संहितायां हनुमान कवचं श्री हनुमद्देवार्पणमस्तु।